महाबल रामेष्ठ फल्गुण सख पिङ्गाक्षोमित विक्रम उदधिक्रमणश्चैव सीताशोक विनाशक लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ठ फल्गुण सखः पिङ्गाक्षोमित विक्रमः उदधिक्रमणश्चैव सीताशोक विनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ठ फल्गुण सखः पिङ्गाक्षोमित विक्रमः उदधिक्रमणश्चैव सीताशोक विनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ठ फल्गुण सखः पिङ्गाक्षोमित विक्रमः उदधिक्रमणश्चैव सीताशोक विनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ठ फल्गुण सखः पिङ्गाक्षोमित विक्रमः उदधिक्रमणश्चैव सीताशोक विनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ठ फल्गुण सखः पिङ्गाक्षोमित विक्रमः उदधिक्रमणश्चैव सीताशोक विनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ठ फल्गुण सखः पिङ्गाक्षोमित विक्रमः उदधिक्रमणश्चैव सीताशोक विनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।